वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेभ्यः नमः। परह्यस्तने सत्रे अस्माभिः एतत् ज्ञातमासीत्। यक्षः मेघम् उद्दिश्य वदति कुरुक्षेत्रं गच्छतु, तदनन्तरं सरस्वती नदी यत्र अस्ति तत्र गच्छतु, सारस्वतीनाम् अपाम् अभिगमं करोतु इति उक्तम् अस्ति। तदवसरे मया कृतम् एकं प्रमादं केवलं वक्तुम् इच्छामि। अपशब्दः नित्यबहुवचनान्तः इति मया उक्तमस्ति, किन्तु प्रायः द्विवारम् अपः अपः इति मया प्रयोगः कृतः अस्ति। किन्तु शब्दः तथा नास्ति, नित्यबहुवचनान्तः। आपः आपः अद्भिः अद्भ्यः अद्भ्यः अपाम् अप्सु इति रूपाणि भवन्ति। प्रथमा विभक्तौ द्वितीया विभक्तौ च आपः इत्येव रूपं क्षन्तव्यम्। ततः अग्रे अग्रिमः श्लोकः अस्ति। तस्माद् गच्छेरनुकनखलं शैलराजावतीर्णां जह्नोः कन्यां सगरतनयस्वर्गसोपानपङ्क्तिम् गौरीं वक्त्रभ्रुकुटिरचनां या विहस्येव फेनैः शम्भोः केशग्रहणमकरोत् इन्दुलग्नोर्मिहस्ता इति अग्रिमः श्लोकः। तस्मात् गच्छेः अनुकनखलं शैलराजावतीर्णां जह्नोः कन्यां सगरतनयस्वर्गसोपानपङ्क्तिं गौरीं वक्त्रभ्रुकुटिरचनां या विहस्य इव फेनैः शम्भोः केशग्रहणम् अकरोत् इन्दुलग्नोर्मिहस्ता इति पदविभागः। सरस्वत्याः नद्याः जलपानस्य अनन्तरं ततः अग्रे गच्छतु, तत्र कनखलम् इति स्थानमस्ति। हरिद्वार समीपे अस्ति इति श्रुतं मया। कनखल् इति नाम्ना इदानीमपि श्रूयते। गंगा हिमालयात् आगच्छति, तदनन्तरं गंगायाः प्रवाहः विशालः भवति इति वदन्ति। अतः अनुकनखलम्, कनखलम् इति कश्चन पर्वतः, कनखलपर्वतस्य समीपे अनुकनखलम्, कनकलाद्रेः समीपे शैलराजावतीर्णां जह्नोः तनयां कन्यां गच्छेः। ततः अनन्तरं भवान् कनखलपर्वतस्य समीपे या गंगा आगच्छति सा तत्र शैलराजात् अवतीर्णा अस्ति। शैलराजः हिमालयः, हिमालयात् गंगा तत्र अवतीर्णा अस्ति, समतल भूमिं प्रति तत्र आगच्छति। अतः शैलराजावतीर्णां जह्नोः कन्या, गंगायाः अन्यत् नाम अस्ति जाह्नवी इति, जह्नुतनया इति। कथां वयं जानीमः चेत् ज्ञातुं शक्नुमः। जह्नुमहर्षिः गंगां पीतवान् आसीत्, अनन्तरं सः कर्णात् तां बहिः प्रेषितवान्, अतः सा जह्नोः कन्या जाह्नवी इति नाम प्राप्तवती। अतः जह्नोः कन्यां गच्छेः, भवान् गंगां नदीं गच्छतु इति तात्पर्यम्। सा च गंगा कीदृशी अस्ति इति चेत् सगरतनय स्वर्गसोपानपङ्क्तिः। श्रीमद्रामायणे एषा कथा प्रसिद्धा अस्ति, गंगावतरणस्य कथा।
चंपो रामायणेऽपि विस्तरेण अस्ति। सगरस्य 60,000 पुत्राः ये आसन् ते यज्ञाश्वस्य अन्वेषणं कुर्वन्तः पाताललोकं गच्छन्ति। तत्र कपिलमहर्षेः आश्रमे इन्द्रेण सह अश्वः तत्र स्थापितः भवति। तत्र गत्वा सगरपुत्राः सर्वे कपिलमहर्षिं दृष्ट्वा सः एव अश्वं चोरितवान् स्यात् इति मत्वा तं पीडयन्ते। तदा कुपितः सः कपिलमहर्षिः एतान् 60,000 सगरपुत्रान् सर्वान् अपि भस्मीकरोति। तर्हि तेषां स्वर्गगमनस्य कः मार्गः इति चेत् यदि भस्मराशेः उपरि गंगा प्रवहति तर्हि तेषां स्वर्गप्राप्तिः इति ज्ञातं भवति। तदर्थम् अन्तरमागतः भगीरथः प्रयत्नं करोति। भगीरथः प्रयत्नं कृत्वा गंगामुद्दिश्य तपः कृत्वा, विस्तरेण कथा अस्ति, अहमधिकं न वदामि। भूलोकमानीय अनन्तरं पातालं प्रत्यपि गंगानदीं नीतवान्। यदा गंगा तस्य भस्मराशेः उपरि गता अभवत् तदा सगरपुत्राः सर्वेपि स्वर्गं प्राप्तवन्तः। अतः सगरतनयाः ये आसन् 60,000 संख्याकाः, तेषां सगरतनयानां स्वर्गगमने एषा गंगा सोपानपङ्क्तिः इव आचरितवती। अतः गंगा अस्ति, सा जह्नोः कन्यापि अस्ति, सरतनय स्वर्ग सोपानपङ्क्तिः अपि अस्ति। तादृशीं गंगां नदीं त्वं गच्छेः। कुत्र इति चेत् अनुकनखलम्। अनुकनखलं शैलराजावतीर्णां जह्नोः कन्यां सगरतनय स्वर्ग सोपानपङ्क्तिं त्वं गच्छेः। अनन्तरं गौरी वक्त्र भ्रुकुटी रचना या विहस्येव फेनैः शंभोः केशग्रहणमकरोत् इंदुलग्नोर्मिहस्त। अत्र कविः अत्यन्तं चमत्कारतया वर्णनं करोति। एषा गंगा कुत्र तिष्ठति इति चेत् शंकरस्य जटाजूटे एषा तिष्ठति। भगवतः शंकरस्य कपर्दम् आरुह्य एषा उपविशति। तत् पश्यति चेत् भगवतः शंकरस्य अन्या पत्नी या अस्ति, उमा अस्ति, गौरी अस्ति, तस्याः अत्यन्तं कोपः भवति। तदर्थं सा किं करोति इति चेत् वक्त्र भ्रुकुटी रचनां करोति। मुखे भ्रुकुटी रचना, भ्रुकुटीभङ्गं करोति। अत्यन्तं कोपयितुं वयं भ्रुकुटीभङ्गं कुर्मः। अतः एव एषा गौरी वक्त्र भ्रुकुटी रचनां कृतवती अस्ति। तथा सा कृतवती चेदपि वक्त्र भ्रुकुटी रचनां गौरीमपि दृष्ट्वा एषा गंगा किं करोति इति चेत् तां महोदय म्यूट मध्ये अस्ति भवान्, किञ्चित् म्यूट भवतु। महोदय म्यूट मध्ये अस्ति भवान्, म्यूट अनम्यूट। हाँ इदानीं श्रूयते। हाँ इदानीं श्रूयते महोदय, क्षम्यताम्। एतावत्पर्यन्तम् उक्तं न श्रुतं तर्हि? हाँ आमां किञ्चित् अर्धनिमिषे यावत्। न इदानीम् आरम्भतः उक्तं न श्रुतं महोदय? श्रुतं महोदय, इदानीमेव। अस्तु अस्तु, अकस्मात् जातं स्यात्। अस्तु नाम तर्हि शंभोः शिरसि एषा उपविष्टा अस्ति। सा कथम् इति चेत् केशग्रहणम् अकरोत्। भगवतः शंकरस्य केशग्रहणं सा अकरोत्। कथम् इति चेत्
इन्दुलग्न ऊर्मिहस्ता। ईश्वरस्य शिरसि इन्दुः चन्द्रः अस्ति। चन्द्रे गङ्गायाः ऊर्मिः नाम तरङ्गः तत्र गता अस्ति, तत्र लग्ना अस्ति इव। अतः इन्दुलग्न ऊर्मिः एव एतस्याः हस्तः। इन्दुलग्नोर्मिहस्ता सती एषा गङ्गा गौरी वक्त्रभ्रुकुटिरचनां गौरी विहस्य इव उपविष्टवती अस्ति। तादृशी गंगां भवान् सेवतां, गंगां गच्छेत् भवान्। तर्हि अन्वयः तस्मात् अनुकनखलं शैलराजावतीर्णां जह्नोः कन्यां सागरतनय स्वर्ग सोपान पंक्तिं गंगाम् इति अध्याहारः करणीयः। गंगां गच्छेः, त्वं गच्छेः। या च गंगा वक्त्रभ्रुकुटिरचनां गौरी, गौरीं वक्त्रभ्रुकुटिरचनां विहस्यैव, कैः फेनैः विहस्यैव इंदुलग्नोर्मिहस्ता सती शंभोः केशग्रहणम् अकरोत्। सा गंगा तथा अकरोत्, तादृशी गंगां त्वं गच्छेः इति अस्य अन्वयः। ततः अग्रिमः श्लोकः अस्ति। तदनन्तरम् आसीनानां सुरभितशिलं नाभिगन्धैर्मृगाणां तस्या एव प्रभवमचलं प्राप्य गौरं तुषारैः वक्षस्यध्वश्रमविनयने तस्य शृङ्गे निषण्णः शोभां शुभ्रत्रिनयनवृषोत्कातपङ्कोपमेयाम्। आसीनानां सुरभितशिलं नाभिगन्धैः मृगाणां तस्याः एव प्रभवम् अचलं प्राप्य गौरं तुषारैः वक्ष्यसि अध्वश्रम विनयने तस्य शृङ्गे निषण्णः शोभां शुभ्रत्रिनयन वृषोत्खात पंकोपमेया इति पदविभागः। गंगा नद्याः दर्शनं भवति, गंगां गच्छति भवान्, तदनन्तरमस्ति साक्षात् हिमालयः अस्ति। सः हिमालयः कः इति चेत् तस्याः एव प्रभवः। तस्याः पूर्वतनश्लोके गंगायाः विषयः वर्णितः अस्ति। तस्याः गंगायाः एव प्रभवः उत्पत्तिस्थानं जन्मस्थानमस्ति। एषः अचलः पर्वतः हिमाचलः। तस्याः एव प्रभवम् अचलं नाम हिमालयं प्राप्य। स च हिमालयः कीदृशः अस्ति इति चेत् तुषारैः गौरः अस्ति। हिमालये सर्वत्र तुषाराः भवन्ति। अतः तुषारैः हिमैः हिमाचलः अत्यन्तं गौरः श्वेतः अस्ति। तुषारैः गौरः अस्ति हिमाचलः। तादृशं हिमाचलं प्राप्य पुनः हिमाचलस्य अन्यदेकं विशेषणमस्ति। आसीनानां सुरभितशिलं नाभिगन्धैः मृगाणां तत्र बहवः मृगाः सञ्चरन्ति। कस्तूरी मृगाः, ते मृगाः सञ्चरन्ति। मध्ये मध्ये आगत्य हिमाचले याः याः शिलाः सन्ति तासु शिलासु मध्ये मध्ये ताः आगत्य उपविशन्ति, आसीनाः भवन्ति। अतः तत्र आसीनानां मृगाणां नाभितः यः सुगन्धः आगच्छति तादृश सुगन्धैः नाभिगन्धैः हिमालयस्य शिलाः सर्वाः सुरभिताः भवन्ति। अतः हिमाचलः
आसीनानां मृगाणां नाभिगन्धैः सुरभितशिलः अस्ति हिमाचलः। तादृशं हिमाचलं प्राप्य गंगायाः अनन्तरं हिमाचलं प्राप्नोति। तादृशं हिमाचलं प्राप्य तत्र कस्मिंश्चित् शृङ्गे निषण्णः सन्, शृङ्गं नाम शिखरं, हिमालयस्य बहूनि शिखराणि सन्ति, अतः कस्मिंश्चित् शिखरे निषण्णः सन् उपविष्टः भूत्वा भवान् कीदृशे शृङ्गे इति चेत् अध्वश्रम विनयने शृङ्गे। अध्वश्रमः मार्गायासः, मार्गायासस्य विनयने समर्थः शृङ्गः। अध्वश्रम विनयने शृङ्गे यः शृङ्गः भवतः मार्गायासं परिहर्तुं प्रभवति, तत्र शृङ्गे उपवेशनेन सर्वोऽपि मार्गायासः अपगच्छति। तादृशे शृङ्गे कञ्चित् कालम् उपविशतु। अतः अध्वश्रम विनयने शृङ्गे निषण्णः भवान् तदा किं भवति इति चेत् शुभ्र त्रिनयन वृषोत्कात पंकोपमेयां शोभां वक्ष्यसि। तदा भवतः शोभा नूतना शोभा भविष्यति। कीदृशी शोभा भविष्यति इति चेत् भगवान् शङ्करः अस्ति त्रिनयनः, यस्य त्रीणि नयनानि सन्ति सः त्रिनयनः। त्रिनयनस्य वाहनम् अस्ति वृषभः। वृषभः सः वृषभः अत्यन्तं शुभ्रः भवति। शुभ्रः यः त्रिनयनस्य वृषभः अस्ति, अत्यन्तं श्वेतः शङ्करस्य वृषभः अस्ति, सः किं करोति इति चेत् कदाचित् उत्खननं करोति। स्वशृङ्गाभ्यां शिरसा वा पर्वतस्य उत्खननं करोति। यदा उत्खननं करोति तदा पङ्कः किञ्चित् आगच्छति, तस्य शिरसि लिप्तः भवति। अतः उत्खातः यः पङ्कः अस्ति तादृशस्य पङ्कस्य उपमेयतां भवान् प्राप्नोति। कथम् इति चेत् ईश्वरस्य वृषभः अस्ति, अत्यन्तं श्वेतः अस्ति। सः इदानीं कुत्रचित् उत्खननं कृतवान्, तदर्थं किञ्चित् मृत्तिका या प्रायशः कृष्णवर्णा अस्ति सा आगत्य इदानीं श्वेतस्य वृषभस्य शिरसि उपविष्टा अस्ति। तद्वदेव भवान् इदानीं सम्पूर्णस्य श्वेतस्य हिमाचलस्य कस्मिंश्चित् शिखरे भवान् उपविष्टः अस्ति। भवान् कीदृशः अस्ति इति चेत् पूर्वतनश्लोके उक्तमस्ति वर्णमात्रेण कृष्णः। भवतः शरीरं कृष्णवर्णमस्ति। श्वेतस्य शिखरस्य उपरि कृष्णवर्णः मेघः उपविष्टश्चेत् कथं दृश्यते इति चेत् श्वेतस्य शिवस्य वृषभस्य शरीरे लग्नः पङ्कः इव दृश्यते। अतः तस्य पङ्कस्य शोभां तस्य उपमेयां भवान् वक्ष्यति, त्वं वक्ष्यसि। अतः श्लोकस्य अन्वयः एवम्। आसीनानां मृगाणां नाभिगन्धैः सुरभितशिलं तुषारैः गौरं तस्याः एव प्रभवम् अचलं। गंगायाः एव प्रभवम् अचलं पर्वतं प्राप्य भवान् त्वम् अध्वश्रम विनयने शृङ्गे, तस्य हिमाचलस्य अध्वश्रम विनयने शृङ्गे निषण्णः सन् शुभ्र त्रिनयन वृषोत्कात पंकोपमेयां शोभां वक्ष्यसि। ततः अग्रे श्लोकः अस्ति। तं चेद्वायौ सरति सरलस्कन्धसङ्घट्टजन्मा
बाधेतोल्का क्षपित चमरी बालभारो दवाग्निः अर्हस्येनं शमयितुमलं वारिधारा सहस्रैः आपन्नार्ति प्रशमन फलाः संपदो ह्युत्तमानाः तं चेत् वायौ सरति सरल स्कंध संघट्ट जन्मा बाधेत उल्का क्षपित चमरी वालभारो दवाग्निः अर्हसि वालभारः दवाग्निः अर्हसि एनं शमयितुम् अलं वारिधारा सहस्रैः आपन्नार्ति प्रशमन फलाः संपदः हि उत्तमानाः हिमालय पर्वत पर्यन्तं भवान् गतवान् अस्ति एकं शिखरमपि आरुह्य उपविष्टवान् अपि अस्ति तं पर्वतं कदाचित् अग्निः बाधते किमर्थम् अग्निः बाधते इति चेत् कदाचित् वायौ सरति सति यदा वायुः सम्यक् वाति प्रवहति तस्मिन् समये कदाचित् अग्निः दवाग्निः अरण्याग्निः सः तत्र कथम् उत्पन्नः भवति इति चेत् सरल स्कंध संघट्ट जन्मा सरल वृक्षाः ये सन्ति सर्ज वृक्षाः ये सन्ति देवदारु वृक्षाः सन्ति सरल वृक्षाणां स्कन्धाः नाम शाखाः सन्ति शाखानां परस्परं संघट्टनं यदा भवति तदा कदाचित् अग्निः जायते अतः सरल स्कंध संघट्ट जन्मा दवाग्निः वायौ सरति सति यदि तं हिमाचल पर्वतं बाधेत तर्हि भवान् तद् शमयतु इति अग्रे वदति पुनः एकं विशेषणम् अस्ति दवाग्निः कीदृशः इति चेत् उल्का क्षपित चमरी बालभारः तत्र अनेकाः चमरी मृग्यः चमर्यः सञ्चरन्त्यः भवन्ति चमरीणां पुच्छं यदस्ति तद् अत्यन्तं सुन्दरं दीर्घं भवति इति प्रसिद्धिरस्ति तासां चमरीणां वालभारः वालबाल उभयोरभेदः बकारः दृश्यते अत्र चमरी वालभारः यः अस्ति सः एतादृश अग्निना किं भवति इति चेत् उल्का क्षपितः भवति उल्का शब्दस्य अत्र स्फुलिङ्गः अग्निस्फुलिङ्गः इत्यर्थः अस्य अग्नेः स्फुलिङ्गैः चमरीबालः कदाचित् क्षपितः भवति दग्धः भवति येन अग्निना चमरी मृगीणां वालभारः नाम केशभारः यः अस्ति सः सर्वोऽपि क्षपितः भवति तादृशः अग्निः अस्ति चेत् दवाग्निः उल्का क्षपित चमरी बालभारः दवाग्निः तं हिमालयं यदि बाधेत तर्हि भवान् एनम् अग्निं वारिधारा सहस्रैः सहस्र जलधाराभिः वारिधारा सहस्रैः अलं शमयितुम् अर्हसि अलं नाम अत्र साकल्येन संपूर्णतः तम् अग्निं भवान् शमयितुम् अर्हति किंचिदपि अग्निः शिष्टः यथा न भवेत् तथा साकल्येन तादृशम् अग्निं भवान् शमयितुम् अर्हति यदा भवान् हिमालयं गच्छति तत्र कदाचित् अग्निं पश्यति चेत् यश्च अग्निः किं करोति इति चेत् याः चमर्यः सन्ति मृग्यः तासां वालभारः यः अस्ति तत् सर्वमपि क्षपयन्ति तत् सौन्दर्यं सर्वं दग्धं करोति अग्निः अतः तादृशस्य अग्नेः शमनं करोतु किमर्थम् इति चेत् अन्तिमा पङ्क्तिः अस्ति आपन्नार्ति प्रशमन फलाः संपदो हि उत्तमानाम्
उत्तमानां सम्पदः याः सन्ति सत्पुरुषाणां सम्पत्तयः याः सन्ति तासां किं फलम् इति पृष्टे सति आपन्नार्तिप्रशमनमेव तस्य फलम्। आपन्नानां कष्टपीडितानां दुःखितानाम् आर्तेः दुःखस्य पीडायाः प्रशमनमेव तस्य फलम्। भवतः समीपे इदानीं किमस्ति? जलमस्ति, जलरूपा सम्पत्तिः अस्ति। तस्याः सम्पत्तेः फलं किमिति चेत् आर्तानाम् आर्तेः प्रशमनमेव फलम् अस्ति। अतः भवतः मेघस्य जलस्यापि सार्थक्यं भवति। अत्र पुनः अर्थान्तरन्यासालङ्कारः। एकः विशिष्टः प्रसङ्गः वर्णितः अस्ति, अन्यः सामान्यः प्रसङ्गः। अतः आपन्नार्तिप्रशमनफलाः उत्तमानां सम्पदः भवन्ति खलु, तस्मात् कारणात् भवता एतत् कार्यं करणीयमेव। तर्हि अन्वयः वायौ सरति सति सरलस्कन्धसङ्घट्टजन्म उल्काक्षपितचमरी बालभारः दवाग्निः तं बाधेत चेत् वारिधारा सहस्रैः एनम् अलं शमयितुम् अर्हसि त्वं। किमर्थम् इति चेत् उत्तमानां सम्पदः आपन्नार्तिप्रशमनबलाः हि भवन्ति खलु, तदर्थं तत् कार्यम् अवश्यं करोतु। अग्रिमः श्लोकः। तत्र व्यक्तं दृशति चरणन्यासमर्धयेन्दुमौलेः शश्वत्सिद्धैः उपहृतबलिं भक्तिनम्रः परीयाः यस्मिन् दृष्टे करणविगमादूर्ध्वमुद्धूतपापाः कल्पिष्यन्ते स्थिरगणपदप्राप्तये श्रद्धदानाः। तत्र व्यक्तं दृशति चरणन्यासम् अर्धेन्दुमौलेः शश्वत सिद्धैः उपहृतबलिं भक्तिनम्रः परीयाः यस्मिन् दृष्टे करणविगमात् ऊर्ध्वम् उद्धूतपापाः कल्पिष्यन्ते स्थिरगणपदप्राप्तये श्रद्धधानाः। हिमालयं गच्छतु, तत्र कदाचित् दवाग्निः दृश्यते चेत् वारिधारा सम्पातैः दवाग्नेः शमनमपि करोतु। पुनः तत्र अग्रे गच्छति चेत् कुत्रापि दृशति नाम शिलायां, दृशत् नाम शिला, दृशति शिलायां कदाचित् भगवतः शङ्करस्य चरणचिह्नानि दृश्येरन्। व्यक्तं तत्र निश्चयेन व्यक्तं भवति, अभिव्यक्तं भवति। किमिति चेत् चरणन्यासः न्यक्तः भवति। चरणन्यासः चरणचिह्नं कस्य इति चेत् अर्धेन्दुमौलेः, यस्य मौलौ अर्धेन्दुः अस्ति, अर्धचन्द्रः अस्ति। अतः अर्धेन्दुमौलिः नाम भगवान् शङ्करः। भगवतः शङ्करस्य चरणन्यासं पश्यति भवान्, चरणन्यासः तत्र व्यक्तः भवति। अतः अर्धेन्दुमौलेः चरणन्यासः दृशदि व्यक्तः भवति। दृशदि नाम शिलायां, शिलायां भगवतः शङ्करस्य पदचिह्नं व्यक्तं भवति। तच्च शश्वत सिद्धैः उपहृतबलिः भवति। स च पदन्यासः यः अस्ति सः सिद्धैः शश्वत उपहृतबलिः भवति। आकाशे सञ्चरन्तः सिद्धाः साध्याः किन्नराः एते सर्वे सन्ति।
सिद्धाः किं कुर्वन्ति इति चेत् तादृशं चरणन्यासं पश्यन्ति चेत् भगवतः शङ्करस्य चरणचिह्नं पश्यन्ति चेत् तत्र बलिम् उपहरन्ति। तत्र बलिरूपेण अर्पयितुं पुष्पादिकं वा अक्षतादिकं वा किमपि आनीय तत्र बलिम् उपहरन्ति। अतः सः शश्वत् नाम सदा सर्वदा शश्वत् सिद्धैः उपहृत बलिः अस्ति सः चरणन्यासः। अतः शश्वत् सिद्धैः उपहृत बलिं चरणन्यासं भक्तिनम्रः सन् त्वं परीयाः। भवान् भक्त्या नम्रः भूत्वा तद् चरणचिह्नं यदस्ति तस्य प्रदक्षिणं करोतु। परीयाः इण्गतौ धातुः इयात् इति रूपमस्ति प्रथमपुरुषे। त्वम् इयाः इत्युक्ते शम्भोः चरणन्यासः यः अस्ति तं चरणन्यासं प्रदक्षिणीकुरु। अतः भक्तिनम्रः सन् परीयाः परीयाः। किमर्थं तस्य तावद् महत्त्वम् इति चेत् यस्मिन् दृष्टे सति यस्मिन् चरणन्यासे दृष्टे सति तस्य चरणन्यासस्य दर्शनं करोति चेत् कर्णविगमात् ऊर्ध्वं यदा कर्णस्य विगमः भवति, अत्र कर्णशब्दस्य क्षेत्रं शरीरम् इत्यर्थः। शरीरस्य विगमस्य अनन्तरं शरीरत्यागस्य अनन्तरं कर्णविगमात् ऊर्ध्वं शरीरत्यागस्य अनन्तरम् उद्धूतपापाः सन्तः विगतकल्मषाः सन्तः के इति चेत् श्रद्धदानाः पुरुषाः। येषां पुरुषाणां श्रद्धा अस्ति तादृशाः श्रद्धदानाः यस्मिन् दृष्टे सति कर्णविगमात् ऊर्ध्वम् उद्धूतपापाः सन्तः स्थिरगणपदप्राप्तये कल्पिष्यन्ते। अस्य शरीरस्य त्यागानन्तरम् एतेषां मनुष्याणाम् अथवा अन्येषाम् अन्ययोनिषु सम्भूतानां वा अस्य शरीरस्य त्यागानन्तरं स्थिरगणप्राप्तिः भविष्यति। निश्चितरूपेण भगवतः शङ्करस्य गणेषु एकः गणः भवितुम् एकं स्थानं निश्चितमस्ति। तादृशपदप्राप्तये कल्पन्ते ते कल्पिष्यन्ते। अतः यस्मिन् दृष्टे सति श्रद्धधानाः कर्णविगमात् ऊर्ध्वम् उद्धूतपापाः सन्तः स्थिरगणपदप्राप्तये कल्पिष्यन्ते। गणपदस्य प्राप्तिं कर्तुं गणपदप्राप्तये तच्च गणपदं कीदृशम् इति चेत् स्थिरं वर्षद्वयमिति न शाश्वतं तिष्ठति। स्थिरगणपदप्राप्तये एते कल्पिष्यन्ते। तस्मात् कारणात् यत्र भगवतः शङ्करस्य चरणन्यासं पश्यति तत्र निश्चयेन त्वं भक्तिनम्रः सन् परीयाः प्रदक्षिणीकुरु। तत्र दृशदि व्यक्तम् अर्धेन्दुमौलेः चरणन्यासं शश्वत् सिद्धैः उपहृतबलिं चरणन्यासं भक्तिनम्रः सन् परीयाः। यस्मिन् दृष्टे सति श्रद्धदानाः कर्णविगमात् ऊर्ध्वम् उद्धूतपापाः सन्तः स्थिरगणपदप्राप्तये कल्पिष्यन्ते। समापयामि।